नमः सर्वेभ्यः। प्रतिदिनं श्रूयतां मूलम् इत्यस्मिन् कार्यक्रमे सर्वेषां हार्दं स्वागतम्। प्रार्थनया प्रारम्भं कुर्मः। ॐ पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा, संरक्ष्य ननु कुर्याम विश्वं शान्तिसमन्वितम्। अस्मिन् उपक्रमे प्रतिदिनम् अष्ट श्लोकान् शृण्मः। प्रथमम् एकवारं पश्यामः, शृण्मः, अनन्तरं पदच्छेदं पश्यामः पदानाम्, अनन्तरं द्विवारं पुनः शृण्मः अनुवदामः च। अस्मिन् वर्गे अद्य विशेषविभागे कहूत् क्रीडामपि क्रीडामः। मङ्गलरणश्लोकम् अनुवदामः सर्वे। सर्वे कृपया अनुवदन्तु। यस्य ज्ञानदया सिन्धोः अगाधस्यानगा गुणाः, सेव्यतामक्षयो धीराः, सश्रियै च मृताय च। अस्तु, अद्यतनश्लोकान् प्रति गच्छामः। तस्मात् पूर्वं वयं सर्वे जानीमः, वयं नाट्यवर्गे स्मः। यस्तनवर्गस्य अन्तिमं श्लोकं शृणुमः पुनः। अक्षान्तिरीर्ष्यासूयातु दोषारोपो गुणेष्वपि, वैरं विरोधो विद्वेषः, मन्युशोकौ तु शुक्स्त्रियाम्। पदच्छेदम् एवम् अस्ति। वयं सर्वे यस्तनवर्गे श्रुतवन्तः एव। अस्तु, अद्यतन श्लोकम्। पश्चात्तापो नुतापश्च विप्रतीसार इत्यपि, कोपक्रोधामर्षरोष प्रतिघारुक्रुधौ स्त्रियौ। पदच्छेदं पश्यामः। पश्चात्तापः अकारान्त पुंलिङ्ग पश्चात्ताप इति मूलशब्दः, अर्थः अस्ति पश्चात्तापः। अनुवर्तीनां पदानामपि तदेव समानार्थः पश्चात्तापः। अनुतापः अकारान्त पुंलिङ्ग अनुताप मूलशब्दः। विप्रतीसारः अकारान्त पुंलिङ्ग विप्रतीसार मूलशब्दः। पश्चात्तापः अनुतापः विप्रतीसारः, एतेषां पदानां समानलिङ्गम् अस्ति, समान अकारान्तशब्दाः, समानार्थकः अपि। पश्चात्तापः इति अर्थः। अनन्तरं कोपः अकारान्त पुंलिङ्ग कोप मूलशब्दः, अर्थः अस्ति कोपः। अनुवर्तीनां पदानामपि कोप कोपः अर्थः। क्रोधः अकारान्त पुंलिङ्ग क्रोध मूलशब्दः। अमर्षः अकारान्त पुंलिङ्ग अमर्ष मूलशब्दः। रोषः अकारान्त पुंलिङ्ग रोष मूलशब्दः। प्रतिघः अकारान्त पुंलिङ्ग प्रतिघ मूलशब्दः। रुट् शकारान्त स्त्रीलिङ्गपदमस्ति, षट् षष् इति मूलशब्दः। क्रुद् धकारान्त स्त्रीलिङ्ग क्रुद् मूलशब्दः। कोपः क्रोधः अमर्षः रोषः प्रतिघः, एतेषां पदानाम् अर्थः कोपः।
सर्वेषां लिङ्गमपि पुंलिङ्ग समानार्थकपदपदे रूट् अपि च कृद् स्त्रीलिङ्ग पदपदे स्तः शकारान्त रुट् धकारान्त कृत् अर्धः अस्ति कोपः अस्तु पुनः द्विवारं शृणुमः अनुवदामः च पश्चात्तापोऽनुतापश्च विप्रतीसार इत्यपि कोपक्रोधामर्षरोषप्रतिघारुक्रुद्धौ स्त्रियौ पश्चात्तापोऽनुतापश्च विप्रतीसार इत्यपि कोपक्रोधामर्षरोषप्रतिघारुक्रुद्धौ स्त्रियौ शुचौ तु चरिते शीलम् उन्मादश्चित्तविभ्रमः प्रेमानाप्रियता हार्दम् प्रेमस्नेहोऽथ दोहदम् तदच्छेदं पश्यामः शीलम् अकारान्त नपुंसकलिङ्ग शील मूलशब्दः अर्थः अस्ति सुस्वभावः शीलम् इत्युक्ते सुस्वभावः उन्मादः अकारान्त पुंलिङ्ग उन्माद मूलशब्दः अनन्तरं चित्तविभ्रमः अकारान्त पुंलिङ्ग चित्तविभ्रम मूलशब्दः उन्मादः चित्तविभ्रमः एतयोः समान अर्थः अस्ति चित्तविभ्रमः अनन्तरम् अनुवर्तिनां पदानां समानार्थः स्नेहः प्रथमं प्रेम नकारान्त पुंलिङ्ग प्रेमन् मूलशब्दः अनन्तरं प्रियता आकारान्त स्त्रीलिङ्ग प्रियता मूलशब्दः हार्दम् अकारान्त नपुंसकलिङ्ग हार्द मूलशब्दः प्रेम नकारान्त नपुंसकलिङ्ग प्रेमन् मूलशब्दः स्नेहः अकारान्त पुंलिङ्ग स्नेह मूलशब्दः अत्र अन्तिमं पदं दोहदम् अस्ति तस्य पदस्य स्पृहा इति अर्थः अन्येषां प्रेम प्रियता हार्दं प्रेम स्नेहः एतेषां पदानां स्नेहः इति अर्थः दोहदम् इति पदस्य अर्थः स्पृहा दोहदम् इति अकारान्त नपुंसकलिङ्ग दोहद मूलशब्दः पुनः शृणुमः द्विवारं शुचौ तु चरिते शीलम् उन्मादश्चित्तविभ्रमः प्रेमानाप्रियता हार्दम् प्रेमस्नेहोऽथ दोहदम् शुचौ तु चरिते शीलम् उन्मादश्चित्तविभ्रमः प्रेमानाप्रियता हार्दम् प्रेमस्नेहोऽथ दोहदम् इच्छाकाङ्क्षा स्पृहेहातृट् वाञ्छालिप्सा मनोरथः कामोऽभिलाषस्तर्षश्च सोऽत्यर्थं लालसा द्वयोः पदविश्लेषणं पश्यामः प्रथमम् इच्छा अस्मिन् श्लोके पदानाम् अर्थः स्पृहा समानार्थकः सर्वे शब्दाः इच्छा आकारान्त स्त्रीलिङ्ग इच्छा मूलशब्दः काङ्क्षा आकारान्त स्त्रीलिङ्ग काङ्क्षा मूलशब्दः स्पृहा आकारान्त स्त्रीलिङ्ग स्पृहा मूलशब्दः ईहा आकारान्त स्त्रीलिङ्ग ईहा मूलशब्दः तृट् शकारान्त स्त्रीलिङ्ग तृश् शकारान्तपदमस्ति तृश् मूलशब्दः वाञ्छा आकारान्त स्त्रीलिङ्ग वाञ्छा मूलशब्दः लिप्सा आकारान्त स्त्रीलिङ्ग लिप्सा इति मूलशब्दः मनोरथः अकारान्त पुंलिङ्ग मनोरथ मूलशब्दः
काम अकारांत पुंलिंग काम मूलशब्द अनंतरम अभिलाष अकारांत पुंलिंग अभिलाष मूलशब्द अनंतरम तर्ष अकारांत पुंलिंग तर्ष मूलशब्द एतेषां पदानां अर्थः अस्ति स्पृहा इच्छा कांक्षा स्पृहा ईहा तृट् वांछा लिप्सा एतेषां पदानां लिङ्गः स्त्री लिङ्गम् अस्ति मनोरथः कामः अभिलाषः तर्षः पुल्लिङ्ग पदानि अन्ते अन्ते लालसा इति एकं पदम् अस्ति तस्य अन्यः अर्थः अति प्रीति अति प्रीतिः आकारान्त लालसा मूलशब्दस्य पुल्लिङ्गं वा स्त्रीलिङ्गं वा द्वयोः लिङ्गयोः भवितुम् अर्हति लालसा इत्युक्ते अतिप्रीतिः द्विवारं पुनः शृणुमः इच्छा काङ्क्षा स्पृहेहा तृट् वाञ्छा लिप्सा मनोरथः कामोऽभिलाषस्तर्षश्च सोऽत्यर्थं लालसा द्वयोः इच्छा काङ्क्षा स्पृहेहा तृट् वाञ्छा लिप्सा मनोरथः कामोऽभिलाषस्तर्षश्च सोऽत्यर्थं लालसा द्वयोः अग्रे सरामः उपाधिर्नाधर्मचिन्ता पुंस्याधिर्मानसी व्यथा स्याच्चिन्ता स्मृतिराध्यानम् उत्कण्ठोत्कलिके समे अवच्छेदं पश्यामः उपाधिः इकारान्त पुंलिङ्ग उपाधि मूलशब्दः धर्मचिन्ता आकारान्त स्त्रीलिङ्ग धर्मचिन्ता मूलशब्दः उपाधिः धर्मचिन्ता एतयोः अर्थः अस्ति धर्मविचारः अनन्तरम् आधिः इकारान्त पुंलिङ्ग आधि मूलशब्दः अर्थः आधिः इत्युक्ते मनः पीडा अनन्तरं चिन्ता आकारान्त स्त्रीलिङ्ग चिन्ता मूलशब्दः स्मृतिः इकारान्त स्त्रीलिङ्ग स्मृति मूलशब्दः आध्यानम् अकारान्त नपुंसकलिङ्ग आध्यान मूलशब्दः चिन्ता स्मृतिः आध्यानम् एतेषां पदानाम् अर्थः स्मरणम् चिन्ता स्मृतिः आध्यानम् अनन्तरम् उत्कण्ठा आकारान्त स्त्रीलिङ्ग उत्कण्ठा इति मूलशब्दः अनन्तरम् उत्कलिका आकारान्त स्त्रीलिङ्ग उत्कलिका मूलशब्दः उत्कण्ठा अपि च उत्कलिका एतयोः अर्थः कामादिजस्मृतिः पुनः शृणुमः उपाधिर्नाधर्मचिन्ता पुंस्याधिर्मानसी व्यथा स्याच्चिन्ता स्मृतिराध्यानम् उत्कण्ठोत्कलिके समे उपाधिर्नाधर्मचिन्ता पुंस्याधिर्मानसी व्यथा स्याच्चिन्ता स्मृतिराध्यानम् उत्कण्ठोत्कलिके समे उत्साहोऽध्यवसाय स्यात् सवीर्यमतिशक्तिभाक् कपटोऽस्त्रीव्याजदम्भः उपधयश्चत्मकैतवे पदच्छेदं पश्यामः उत्साहः अकारान्त पुंलिङ्ग उत्साह मूलशब्दः अतः अस्ति समानम् उत्साहः अध्यवसायः अकारान्त पुंलिङ्ग अध्यवसाय मूलशब्दः उत्साहः अध्यवसायः अतः समानम्
उत्साह एव वीर्यम् अकारान्त नपुंसकलिङ्ग वीर्य मूलशब्दः अनन्तरम् अतिशक्तिभाक् जकारान्त पुंलिङ्ग अतिशक्तिभाच् इति मूलशब्दः जकारान्तः अस्ति वीर्यम् अतिशक्तिभाक् द्वयोः अर्थः अतिसहिताध्यावसायः इति अनन्तरं कपटः अकारान्त कपट मूलशब्दस्य पुल्लिङ्गं वा नपुंसकलिङ्गं वा निष्पादनं भवितुम् अर्हति अर्धः अस्ति कपटः एव व्याजः अकारान्त पुंलिङ्ग व्याज मूलशब्दः दम्भः अकारान्त पुंलिङ्ग दम्भ मूलशब्दः उपधिः इकारान्त पुंलिङ्ग उपधि मूलशब्दः छद्यम् इति नकारान्त नपुंसकलिङ्ग छद्यन् मूलशब्दः नकारान्तः अस्ति अनन्तरं कैतवम् अकारान्त नपुंसकलिङ्ग कैतव मूलशब्दः कपटः व्याजः दम्भः उपधिः छद्यं कैतवम् एतेषां पदानाम् अर्थः कपटः पुनः शृणुमः साहोध्यवसाय स्यात् सवीर्यमतिशक्तिभाक् कपटोऽस्त्री व्याजदम्भः उपधयश्चत्मकैतवे साहोध्यवसाय स्यात् सवीर्यमतिशक्तिभाक् कपटोऽस्त्री व्याजदम्भः उपधयश्चत्मकैतवे अत्र छद्मम् अस्ति छद्मं नकारान्त छद्मन् मूलशब्दः अस्तु अग्रे सरामः कुसृतिर्निकृतिशाठ्यम् प्रमादोऽनवधानता कौतूहलम् कौतुकम् च कुतुकम् च कुतूहलम् पदच्छेदम् पश्यामः कुसृतिः इकारान्त स्त्रीलिङ्ग कुसृति मूलशब्दः निकृतिः इकारान्त स्त्रीलिङ्ग निकृति मूलशब्दः शाठ्यम् अकारान्त नपुंसकलिङ्ग शाठ्य मूलशब्दः कुसृतिः निकृतिः शाठ्यम् एतेषां पदानाम् अर्थः कपटः अनन्तरं प्रमादः अकारान्त पुंलिङ्ग प्रमाद मूलशब्दः अनवधानता आकारान्त स्त्रीलिङ्ग अनवधानता मूलशब्दः प्रमादः अनवधानता एतयोः अर्थः अविमृष्टकृत्यम् अविमृष्टकृत्यं विना चिन्तनं कार्यम् एवम् अर्थः कौतूहलम् अकारान्त नपुंसकलिङ्ग कौतूहल इति मूलशब्दः कौतुकम् अकारान्त नपुंसकलिङ्ग कौतुक मूलशब्दः कुतुकम् अकारान्त नपुंसकलिङ्ग कुतुक मूलशब्दः कुतूहलम् अकारान्त नपुंसकलिङ्ग कुतूहल मूलशब्दः कौतूहलम् कौतुकम् कुतुकम् कुतूहलम् एतेषां पदानाम् अर्थः कौतुकम् एव पुनः शृणुमः कुसृतिर्निकृतिशाठ्यम् प्रमादोऽनवधानता कौतूहलम् कौतुकम् च कुतुकम् च कुतूहलम् कुसृतिर्निकृतिशाठ्यम् प्रमादोऽनवधानता कौतूहलम् कौतुकम् च कुतुकम् च कुतूहलम् आम् अत्र रामायणे प्रथमे काण्डे अस्ति परमकौतूहलम् हि मे वाल्मीकि पृच्छा यदा वाल्मीकिमहर्षि तदा वदति परं कौतूहलम् हि मे इति अर्थः अत्र अपि कौतूहलम् अस्ति पदम् स्त्रीणां विलासबिम्बोकविभ्रमाललितं तथा हेलालीलेत्यमीहावाः
क्रिया श्रृंगार भावजाः पदच्छेदं पश्यामः विलासः अकारान्त पुंलिङ्गपदं विलास मूलशब्दः अस्मिन् श्लोके सर्वेषां पदानां समान अर्थः स्त्रीणां श्रृंगार भावजा क्रिया इति अकारान्त पुंलिङ्ग विलास मूलशब्दः बिम्बोकः अकारान्त पुंलिङ्ग बिम्बोक मूलशब्दः विभ्रमः अकारान्त पुंलिङ्ग विभ्रम मूलशब्दः ललितम् अकारान्त नपुंसकलिङ्ग ललित मूलशब्दः हेला इति आकारान्त स्त्रीलिङ्ग हेला मूलशब्दः लीला आकारान्त स्त्रीलिङ्ग लीला मूलशब्दः हावः अकारान्त पुंलिङ्ग हाव मूलशब्दः पुनः शृणुमः स्त्रीणां विलासबिम्बोक विभ्रमा ललितं तथा हेला लीलेत्यमीहावाः क्रिया श्रृंगार भावजाः अनन्तरं द्रवकेलि परीहासाः क्रीडा लीला च नर्म च व्याजोपदेशो लक्ष्यं च क्रीडा खेला च कूर्दनम् द्रवः अकारान्त पुंलिङ्ग द्रव मूलशब्दः केलिः इकारान्त पुंलिङ्ग केलि मूलशब्दः परीहासः अकारान्त पुंलिङ्ग परीहास मूलशब्दः क्रीडा आकारान्त स्त्रीलिङ्ग क्रीडा मूलशब्दः अनन्तरं लीला आकारान्त स्त्रीलिङ्ग लीला मूलशब्दः नर्म नकारान्त नपुंसकलिङ्ग नर्मन् मूलशब्दः द्रवः केलिः परीहासः क्रीडा लीला नर्म एतेषां पदानाम् अर्थः क्रीडा अनन्तरं व्याजः अकारान्त पुंलिङ्ग व्याज मूलशब्दः अपदेशः अकारान्त पुंलिङ्ग अपदेश मूलशब्दः लक्ष्यम् अकारान्त नपुंसकलिङ्ग लक्ष्य मूलशब्दः व्याजः अपदेशः लक्ष्यम् पदानाम् अर्थः अस्ति स्वरूपाच्छादनम् अनन्तरं क्रीडा आकारान्त स्त्रीलिङ्ग क्रीडा इति मूलशब्दः खेला आकारान्त स्त्रीलिङ्ग खेला मूलशब्दः कूर्दनम् अकारान्त नपुंसकलिङ्ग कूर्दन मूलशब्दः क्रीडा खेला कूर्दनम् समानार्थकाः शब्दाः अर्थः अस्ति कन्दुकादि क्रीडनम् अस्तु पुनः शृणुमः द्रवकेलि परीहासाः क्रीडा लीला च नर्म च व्याजोपदेशो लक्ष्यं च क्रीडा खेला च कूर्दनम् द्रवकेलि परीहासाः क्रीडा लीला च नर्म च व्याजोपदेशो लक्ष्यं च क्रीडा खेला च कूर्दनम् अस्तु इदानीं वयं क्रीडां क्रीडामः सर्वे कृपया कहूट् क्रीडां प्रति आगच्छन्तु अहं कोड् दास्यामि इदानीं कोड् अस्ति 9753388 kahoot.it अत्र गत्वा जालसूत्रे अत्र टङ्कनं कुर्वन्तु ग्रेम् पिन् 9753388 किञ्चित् निरीक्षणं कुर्मः अस्तु
अस्तु ब्राउजर ब्राउजर मध्ये गत्वा अन्यः विंडो उपयुज्य कृपया kahoo.it मध्ये अत्र गेम पिन उपयुज्य अन्ते प्रविशन्तु कृपया ये क्रीडितुम् इच्छन्ति ते सर्वे आगतवन्तः इति चिन्तयामि अस्तु प्रारम्भं कुर्मः एतेषु किं पदं नवसेषु एकम् अस्ति यस्तनवर्गे वयं श्रुतवन्तः अस्तु भीभत्सरसः सम्यक् अन्ते पश्यामः स्कोरबोर्ड विप्रतीसारः अस्मिन् सर्गे अस्मिन् वर्गे श्रुतवन्तः विप्रतीसारः पदस्य अर्थः किम् सम्यक् पश्चात्तापः अनन्तरं पश्यामः स्कोरबोर्ड अनवधानता एतस्य पदस्य अर्थः कः अविमृष्टकृत्यम् अनवधानता उन्मादः पदस्य अर्थः सम्यक् चित्तविभ्रमः लालसा पदस्य को अर्थः अतिप्रीति मा वदन्तु कृपया दोहदं पदस्य अर्थः सम्यक् स्पृहा उपाधिः इति पदस्य को अर्थः उपाधिः इत्युक्ते धर्मविचारः अन्तिमः प्रश्नः अद्यतनवर्गस्य आध्यानं पदस्य को अर्थः सम्यक् स्मरणम् आध्यानम् इत्युक्ते स्मरणम् पश्यामः सर्वे सम्यक् क्रीडितवन्तः अद्य इति चिन्तयामि सर्वेषां कृते अभिनन्दनानि विशेष्य लक्ष्मी महोदये SS अपि च वी महोदयौ अस्तु समापयामः एतत् किञ्चित् वक्तुम् इच्छामि श्रीमद् रामायणे किष्किन्धकाण्डे प्रथमसर्गे एतत्
एषः श्लोकः अस्ति उत्साहो बलवादार्य नात्युत्साहात् परं बलम् सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम् अत्र अद्यतनवर्गस्य श्लोकस्य एकः पदम् अस्ति अत्र उत्साहः इति अस्तु रामायणे एतद् एषः श्लोकम् श्लोकः अस्ति अस्तु समापयामः अत्र अमृताभियानं कार्यक्रमे अग्रिम कार्यक्रमस्य अग्रिमः कार्यक्रमः अस्ति रविवासरे तत्र श्रीमती अपर्णा पाटील आगत्य प्रवचनानि ददाति कृपया सर्वे आगच्छन्तु यूट्यूब् माध्यमेन भविष्यति अनन्तरं ये इच्छन्ति देशभक्तिगीतानां पाठनं अत्र प्रौढाः कृते अपि च बालानां कृते अपि भवति कृपया अत्र गच्छन्तु tinyurl.com देशगीता इति ये इच्छन्ति ते अस्तु समापयामः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 अस्तु अत्र प्रश्नः अस्ति उपाधिधर्मविचारः इति तदेव अस्ति महोदय एकवारं पुनः पश्यामि कुत्र अस्ति अदे तत्र क्षम्यताम् ये अत्र इदानीं कार्यक्रमः भविष्यति कथामाला कृपया अत्रैव तिष्ठन्तु ये इच्छन्ति श्रोतुं दोहदम् इत्युक्ते स्पृहा इति अस्ति कहूट् मध्ये किमस्ति धर्मविचारः न स्पृहा एव स्पृहा अस्तु क्षम्यतां किञ्चित् विलम्बः जातः इदानीं कादामाला कार्यक्रमः भविष्यति धन्यवादः भगिनि धन्यवादः भगिनि धन्यवादः पुनर्मिलामः धन्यवादः भगिनि धन्यवादः